गं गणपतये नमः। श्री गणेश प्रातस्मरणम्। प्रातः स्मरामि गणनादमनादबन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिकण्डनचण्डदण्डम् आखण्डलादिसुरनायकबृन्दवन्द्यम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोका दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुद्धाय सततं यः पठेत् प्रयतः पुमान् इति श्री गणेश प्रातस्मरणस्तोत्रम्। ॐ गं गणपतये नमः।